வாசுதேவாய. ஹரே கிருஷ்ணா. இப்போ பகவத்கீதா இல்லை, இன்ஃபேக்ட் ஸ்ரீமத் பாகவதம் ஸ்டார்ட் பண்ணலாம். ஸ்கிரீன் தெரியுதுங்களா? தெரியுது மாதாஜி. தெரியுது. ஹரே கிருஷ்ணா. தெரியுது மாதா. எல்லாருக்கும் ஹரே கிருஷ்ணா. 1.1.1. जन्माद्यस्य यतोऽन्वयादितरतश्चात्वेगविज्ञास्वरात् तेने ब्रह्महृदाये आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषां दाम्ना स्वेन सदा निरष्टकुहकं सत्यं परं धीमहि। हरे कृष्णा। ஓம் நமோ பகவதே வாசுதேவாய. ஜன்மாத்யஸ்ய तेषु யதோன்மயாதிதேஷு அவிஞேஸ்வராத் தேனே आदिकवये मुह्यन्ति यत्सूरयः। தேஜோ यत्र त्रिसर्गो मृषा नाम्ना स्वेन सदा निरस्तकुहकं परं धीमहि। परं धीमहि। हरे कृष्णा। 1.1.2. धर्मः प्रोचितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवतं महामुनिकृते किं वा परेरीश्वर साध्यो हृदयवरुदयत्र कृतिभिः शुश्रूषुभिस्तर्चनात्। निर्मत्सराणां सदा वेद्यं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सत्यो हृदि अवरुध्येत्र हृदिभिः शुश्रूषुभिस्तक्षणात्। हरे कृष्णा। 1.1.3. निगमकल्पतरोर्गलितं फलं सुखमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकः। निगमकल्पतरोर्गलितं फलं सुखमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। 1.1.10. हरे कृष्णा। प्रायेण अल्पायुष शब्दे कलौ अस्मिन् युगे जनाः मण्डाः सुमण्डमतयो मण्डभाग्या हि उपादृताः। प्रायेणाल्पायुषः सभ्यकलावस्मिन् युगे जनाः मन्दाः सुमन्दमतयो मन्दभाग्य हि उपद्रुताः। Na 1.2.4. Hare Krishna. Narayanam namaskrityam naram chaiva narotamam devim saraswatim vyasam tato jayam udiraye. நாராயணம் நமஸ்கிருத்யம் நரோத்தமம் தேவீம் சரஸ்வதீம் ததோ ஜயம் உதீரயேத். Hare Krishna. 1.2.6. Savai pumshan paro dharmo yato bhaktiradhokshaje ahaituki apratihata yatatma suprasidati. சவை பரோ தர்மோ Hare Krishna. 1.2.7. Vasudeve Bhagavati Bhakti Yoga Prayojitah Janayasyashu Vairagyam Jnanam Chayadaitukam. वासुदेवे भगवति योगप्रयोजितः जनयति अहैतुकम्। 1.2.8 Hare Krishna. Dharmah स्वनिष्ठितः पुंसान् विश्वक्षेण कदाशुयः नोत्पादयेयति रतिं श्रम एव हि केवलम्। केवलम्। Vadanti tattva tat sorry 1.2.11 Vadanti tat tattva viddas tattvam yajnanamadvayam brahmeti paramatmeti bhagavaniti sabdyate. वदन्ति तत्तत्त्वविदस्तत्त्वं ज्ञानमद्वयं परमात्मेति भगवानिति सर्वते। 1.2.13 अत पुंबी द्विज श्रेष्ठा वर्णाश्रम विभागशः स्वनुष्ठितस्य धर्मस्य संसिद्धिर्हरितोषणम्। 1.2.17 Hare Krishna. Shrinvatam swakatha Krishna punya shravana kirtanah hridayantasto hi abhadrani vidunoti suhrit sadam. शृण्वतां 1.2.18 नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया भगवती उत्तमश्लोके भक्तिर्भवति नैष्टुकी। नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया भगवती भक्तिर्भवति नैष्टिकी। 1.2.19 Hare Krishna. Tada rajastarmo bhavah kamalobodayasyaye cheta eter anavidham sthitam sattve prasidati. तदा प्रसीदति। 1.2.20 एवं प्रसन्न मनसो भगवद् भक्ति योगतः भगवत् तत्त्व विज्ञानं मुक्त संगश्च जायते। एवं प्रसन्न मनसो भगवत् तत्त्व विज्ञानं संगश्च जायते। 1.3.28 Emperor verse Hare Krishna. Ete chamsa kalau pumshah Krishnastu Bhagavan swayam Indrari vyakulam lokam hridayante yuge yuge. एते चांसकला पुंसः कृष्णस्तु भगवान् स्वयं व्याकुलं लोकं हृदयन्ते युगे। Hare Krishna. 1.2.28 29 Vasudeva para deva Vasudeva paramakah Vasudeva para yoga Vasudeva para kriyah. Vasudev परागुणः वासुदेव परामकः वासुदेव परायोगः वासुदेव पराक्रियः। Vasudeva param jnanam Vasudeva param tapah Vasudeva Vasudeva param dharma Vasudeva paragatihi. Madam படிக்கவே இல்லை. 1.3.43 Hare Krishna. Krishne swadamopagate dharma jnana dibi saha kalo nashta drishamesha puranarko dunoditah. कृष्णे स्वदामो भगते धर्मज्ञानदीभिः कलौ नष्टदृशां एष पुराणोत्पदूनोदितः। 1.5.10 Hare Krishna. Nayat vachas-chitra padam harir-yasho jagat pavitram pragrinita karichit tadvayasa तं तीर्थं मुशन्ति मानसा न यत्र हंसा निरमन्ति उशीक्षयाः। नयत्पतं हरेर्यं प्रकृणीत तत्पायसं तीर्थं मानसा यत्र हंसा निरमन्ति। न यद्वचश्चित्रपदं हरेर्यशो जगत्पवित्रं प्रगृह्णीति कर्हिचित् तद्वायसं तीर्थं मुशन्ति मानसा न यत्र हंसा निरमन्ति उशीक्षयाः। नयत्वचत्रपदं हरेर्यतो जगत्पवित्रं प्रगृह्णीत पायसं तीर्थं मानसा हंसा निरमन्ति। Krishna. 1.5.11 Hare Krishna. Tatva visargo janataga viplavo yasmin pratislokam abadhavyati namani anantasya yashon kinathani yad shrinvanti gayanti grinanti sadavah. विसर्गो जनताः नामानि अनन्तस्य यशोऽङ्गितानि तद्वाग्विसर्गो जनतागविप्लवो यस्मिन् प्रतिश्लोकमबधाव्यति अपि नामानि अनन्तस्य यशोऽङ्कितानि यद् शृण्वन्ति गायन्ति गृह्णन्ति साधवः। विसर्गो जनताः विप्लवो नामानि अनन्तस्य यशोऽङ्कितानि गायन्ति। 1.5.17 Hare Krishna. Taktva swadharmam charanabhujam hare bhajan apakvottapate tato yadi yatra kvakvat bhadram abhud amushya kim kovata apnuto bhajatam swadharmatah. Hare Krishna.